Chapter 5, Sloka 16. Jnanena tu tadatjnanam. Jnanena tu tadatjnanam. Jnanena tu tadatjnanam. Yeshanashitamatmanah. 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 Jnanena tu tadatjnanam. येषान्नाशितमात्मनः ज्ञानेन तु तदज्ञानम् येषान्नाशितमात्मनः ज्ञानेन तु तदज्ञानम् येषान्नाशितमात्मनः ज्ञानेन तु तदज्ञानम् येषान्नाशितमात्मनः ज्ञानेन तु तदज्ञानम् येषान्नाशितमात्मनः तेषाम् आदित्यवज्ञानम् तेषाम् आदित्यवज्ञानम् तेषाम् आदित्यवज्ञानम् प्रकाशयति तत्परम् प्रकाशयति तत्परम् प्रकाशयति तत्परम् तेषाम् आदित्यवज्ञानम् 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 प्रकाशयति तत्परम् ज्ञानेन तु तदज्ञानम् येषान्नाशितमात्मनः तेषाम् आदित्यवज्ञानम् प्रकाशयति तत्परम्. Please like and share this video because you could be instrumental in helping someone around the world recite the Srimad Bhagavad Gita, thereby helping them to have a life of unending opulence, victory and prosperity. This is mentioned in chapter 18, sloka 78. Yes, don't forget to buy my book, Leadership Can Be Child's Play. Namaste.